पुरा वृत्रवधे वृत्ते स चाहं च जयैषिणौ आदित्यमुपयातौ स्वो ज्वलन्तं रश्मिमालिनम्। पदच्छेदः चाहं चा अधिकम् अहं स्वो ज्वलन्तं स्वः अधिकं ज्वलन्तं स च सः अधिकं च। विग्रहः वृत्रवधः वृत्रस्य वधः जयैषिणौ जयम् इच्छति इति जयैषि तौ आदित्यम् अदितेः अपत्यं पुमान् आदित्यः तं रश्मिमालिनं रश्मीनां माला रश्मिमाला रश्मिमाला अस्य अस्ति इति रश्मिमाली तम्। अन्वयः पुरा वृत्रवधे वृत्ते जयैषिणौ सः अहं च रश्मिमालिनं ज्वलन्तम् आदित्यम् उपयातौ स्वः। सारांशः पूर्वं यदा वृत्रासुरस्य वधः प्रवृत्तः तदा आवां जटायुः सम्पातिः च किरणमालिनं समुज्ज्वलन्तं सूर्यम् उपगच्छन्तौ आस्व।